अथ श्रीमन्त्रपुष्पाञ्जलि ॐ यज्ञेन देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः यत्र पूर्वे साध्या सन्ति देवाः ॐ राजाधिराजाय साहिने नमो वयम् वै श्रवणाय कुर्महे समे कामानकामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भौज्यं स्वाराज्यं वैराज्यं पारमेष्ठौ राज्यं महाराजमाधिपत्यमयन् समन्तपर्या ये स्या सार्वभौमस्सार्वायुष आन्तादापरार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराणि तदप्रेषश्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुतस्या वसनगृहे आवीक्षितस्य कामप्रे विश्वे देवा सभासदैति ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ऊ